श्रीजनमङ्गलस्तोत्रम्। नमो नमः श्रीहरये बुद्धिदाय दयावते भक्तिधर्माङ्गजाताय भक्तकल्पद्रुमाय च सुगन्धपुष्पहाराद्यैर्विविधैरूपहारकैः सम्पूजिताय भक्तोगैः सिताम्बरधराय च नाम्नामष्टोत्तरशतं चतुर्वर्गमभीप्सतां सद्यः फलप्रदं नॄणां तस्य वक्ष्यामि सत्पतेः। अस्य श्रीजनमङ्गलाख्यस्य श्रीहर्यष्टोत्तरशतनामस्तोत्रमन्त्रस्य शतानन्दऋषिः अनुष्टुप् छन्दः धर्मनन्दनः श्रीहरिर्देवता धार्मिक इति बीजं बृहद्व्रतधर इति शक्तिः भक्तिनन्दन इति कीलकं चतुर्वर्गसिद्ध्यर्थे जपे विनियोगः। अथ ध्यानम्। वर्णिवेशरमणीयदर्शनं मन्दहासरुचिराननाम्बुजं पूजितं सुरनरोत्तमेर्मुदा धर्मनन्दनमहं विचिन्तये। श्रीकृष्णः श्रीवासुदेवो नरनारायणः प्रभुः भक्तिधर्मात्मजो जन्मा कृष्णो नारायणो हरिकृष्णो घनश्यामो धार्मिको भक्तिनन्दनः बृहद्व्रतधरः शुद्धो राधाकृष्णेष्टदैवतः मरुत्सुतप्रियः काली भैरवाद्यतिभीषणः जितेन्द्रियो जिताहारस्तीव्रवैराग्य आस्तिकः योगेश्वरो योगकला प्रवृत्तिरतिधैर्यवान् ज्ञानी परमहंसश्च तीर्थकृतेऽर्थिकार्जितः क्षमानिधिः सदुन्निद्रो ध्याननिष्ठस्तपः प्रियः सिद्धेश्वरः स्वतन्त्रश्च ब्रह्मविद्याप्रवर्तकः पाषण्डोच्छेदनपटुः स्वस्वरूपाचलस्थितिः प्रशान्त मूर्तिनिर्दोषो सुरगुर्वादिमोहनः अतिकारुण्यनयन उद्धवात्वप्रवर्तकः महाव्रतः साधुशीलः साधुविप्रपूजकः अहिंस यज्ञप्रस्तोता साकार ब्रह्मवर्णनः स्वामिनारायण स्वामी कालदोष निवारकः सच्छास्त्रव्यसनः सद्यः समाधिस्थितिकारकः कृष्णार्चास्थापनकरः कोलद्विट्कलितारकः प्रकाशरूपो निर्दम्भः सर्वजीवहितावहः भक्तिसम्पोषको वाग्मी चतुर्वर्गफलप्रदः निर्मत्सरो भक्तवर्मा बुद्धिदातातिपावनः अबुद्धिरुद्ब्रह्मधाम दर्शकश्चापराजितः आसमुद्रान्तसत्कीर्तिः श्रितसंस्कृतिमोचनः उदारः सहजानन्दः साध्वीधर्मप्रवर्तकः
कन्दर्पदर्पदलनो वैष्णव क्रतुकारकः पञ्चायतनसन्मानो नैष्ठिकव्रतपोषकः प्रगल्भो निःस्पृहः सत्य प्रतिज्ञो भक्तवत्सलः अरोषणो दीर्घदर्शी षडूर्मी विजयक्षमः निरहङ्कृतिरद्रोह ऋजुः सर्वोपकारकः नियामकश्चोपशमस्थितिर्विनयवान् गुरुः अजातवैरी निर्लोभो महापुरुष आत्मदः अखण्डितार्षमर्यादो व्याससिद्धान्तबोधकः मनोनिग्रहयुक्तिज्ञो यमदूतविमोचकः पूर्णकामः सत्यवादी गुणग्राही गतस्मयः सदाचारप्रियतरः पुण्यश्रवणकीर्तनः सर्वमङ्गलसद्रूप नानागुणविचेष्टितः इत्येतत्परमं स्तोत्रम् जनमङ्गलसङ्गीतं यः पठेत्तेन पठितं भवेद्वै सर्वमङ्गलम् यः पठेत् शृणुयाद् भक्त्या त्रिकालं श्रावयेच्च वा एतत्तस्य तु पापानि नश्येयुः किल सर्वशः एतत् संसेवमानानां पुरुषार्थ चतुष्टये दुर्लभं नास्ति किमपि हरिकृष्ण प्रसादतः भूतप्रेतपिशाचानां डाकिनी ब्रह्मराक्षसां योगिनीनां तथा बालग्रहादीनामुपद्रवः अभिचारो रिपुकृतो रोगश्चान्योऽप्युपद्रवः अयुतावर्तनादस्य नश्यत्येव न संशयः दशावृत्त्या प्रतिदिनम् अस्याभीष्टं सुखं भवेत् गृहीभिस्त्यागिभिश्चापि पठनीयमिदं ततः इति श्रीशतानन्दमुनिविरचितं श्रीजनमङ्गलाख्यं श्रीहर्यष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्।